हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। वयं श्री अरविन्दस्य श्रीमाता दी मदर इति आङ्ग्लपुस्तकस्य संस्कृत अनुवादं पश्यन्तः स्मः। देव्याः शक्तयः इति विषये परिशीलनं प्रचलति। तत्र चतस्रः शक्तयः इति पूर्वमुक्तं। तत्र प्रथमा शक्तिः महेश्वरी इति वयं तस्य चिन्तनं जातम्। इदानीं महाकाली, वस्तुतः एतत् नाम श्रुत्वा एव भीताः भवन्ति, किन्तु सा अत्यन्त प्रेममयी इति वदन्ति। तत् किम् इति परिशीलयामः। महाकाल्याः प्रकृतिः अन्या एव, न खलु बहुत्वं किन्तु तुङ्गत्वं। शीघ्रं न हि ज्ञानम् अपि तु बलवीर्यं तस्याः विलक्षणगुणः। कार्यसिद्धये शक्तेः प्रचण्ड आवेगः सकलाः सीमाः विघ्नबाधाः च विचूर्णयितुं दिव्या रौद्रता तस्यां वर्तते। तस्याः सकलापि दिव्यता जञ्झासदृश रुद्रकर्मणः प्रखर प्रतापरूपेण स्फुरति। सा अस्ति क्षिप्रतायै शीघ्रता, सद्यः फलप्रद प्रक्रियायै सत्वर साक्षात् प्रहाराय स्वसमक्षस्थ सकल विरोधि वस्तु समुत्सारकाय सम्मुखाक्रमणाय सर्वमपि सा कथं किमर्थं तथा भवति इति वदन्ति। विकराला तस्याः आकृतिः असुरशक्ते नितान्तं भयावहः। निर्दयश्च तस्याः भावः भगवद्वेषिषु, यतो हि समस्तजगतां रणचण्डी सा संग्रामात् पश्चात्पदा न भवति। अपूर्णतां प्रति असहिष्णुः सा मनुष्ये यत् यत् तत्त्वम् अपूर्णत्वपरिहारे अनिच्छुकं तेन तेन सह सा कठोरं व्यवहरति। यत्किमपि दुराग्रहपूर्वकम् अज्ञाने अंधकारे च ग्रस्तं तत् सर्वं प्रति सा सुदारुणा भवति। बहु गंभीरम् अस्मासु सा कार्यं करोति इति अत्र ज्ञातव्यम्। विश्वासघातकतां मिथ्याचारं विद्वेषं प्रति तस्याः कोपः आशुः भीषणश्च शीघ्रं सहजतया भवति। दुर्भावना तत्क्षणम् एव तस्याः कषाघातेन जर्जरिता भवति। भगवत्कार्ये उदासीनता अवहेला अलसता तस्याः असह्याः विषयाः, तादृशान् सा न सहति। एवमेव असमयशायिनं दीर्घसूत्रिणं च सा प्रयोजने सति संताडनैः तीव्रवेदनाव्याकुलं विधाय तत्क्षणं जागरयति। सजवाः रुजवः निर्व्याजाः च संवेगाः निस्संकोचाः परपूर्णाश्च व्यापाराः प्रोज्वलन्ति। ऊर्ध्वगतिः अभीप्सा महाकाल्याः गतिवृत्तयः। आलस्यं यत् भवति, लेजीनेस् इत्यादिकं वदन्ति किल, तत् सर्वदा सा सोढुं न इच्छति। तस्याः सत्वम्
अदम्यं तदीया दृष्टिः संकल्पशक्तिः च पतंगराज उत्पतनवत् समुत्तुंगा सुदूरगामिनी च क्षिप्रौ तस्याः पदक्षेपौ ऊर्ध्वपथे प्रसारितौ तस्याः हस्तौ प्रहारार्थं परित्राणार्थं च। एतत् विशिष्टः विषयः। यतो हि सा अपि माता, तस्याः स्नेहः तदीयक्रोधवत् तीव्रः, तस्याः करुणा गहना प्रगाढा च। यदा सा साधकस्य अंतरे स्वसामर्थ्यसहितं पदं स्थापयितुं पदाधानाय अनुमन्यते तदा संस्तंभिकाः सकलबाधाः आक्रमणकारी रिपवः वा असंहतवस्तुवत् क्षणेन विचूर्ण्यन्ते। यदि सा अस्मासु स्थातुम् इच्छति एतत् सर्वं गच्छति इति। यद्यपि यत् न भवेत् तत्सर्वं गच्छति इति। यद्यपि तस्याः क्रोधः विरोधिनां भयङ्करः, तस्याः दमनकारी प्रचण्डता दुर्बलस्य कातरस्य च पीडाकरी, कातरः भीरुः, तथापि सा महतां शक्तिमताम् उदारचरितानां प्रिया पूजिता च। यतो हि ते अनुभवन्ति यत् तस्याः आघातायाः तेषां भौतिकधारे विद्यमानं विद्रोहितत्वं सामर्थ्ये पूर्णसत्ये च परिणमयन्ति। वक्रं कुटिलं च वस्तुजातं मुद्गरप्रहारैः रुजुकुर्वन्ति, अशुद्धं दोषयुक्तं वा सकलम् अपि समुत्सारयन्ति। तस्याः अनुग्रहात् यत् कार्यम् एकदिनेन सिद्ध्यति तां विना तत् बहु शताब्दिसाध्यं स्यात्। तां विना आनन्दः विशालः गभीरश्च अथवा मृदुलः मधुरः सुन्दरश्च भवेत् नाम, किन्तु सः स्वकीय अनिर्वचनीय प्रगाढतायाः प्रज्वल उल्लासेन प्रज्वलत् विरहितः एव स्यात्। ज्ञानाय सा विजित्वरशक्तिं प्रददाति, सौन्दर्ये सामञ्जस्ये च सा समुच्चाम् ऊर्ध्वारोहिणीं च गतिं समानयति। सिद्धेः मंद दुस्साध्य प्रयासाय सा तं प्रवेगं प्रयच्छति, यः अस्माकं शक्तिं बहुगुणितां कृत्वा दीर्घमार्गं लघूकरोति च। परमानन्दात् उच्चतमशिखरात् उदात्तमं लक्ष्यात् विशालतमदृष्टेः अवरं किमपि तां तर्पयितुं न शक्नोति। तां सन्तोषयितुम् अन्ये केऽपि न शक्नुवन्ति। अतः तस्यामेव अस्ति भगवतः विजयिनी शक्तिः। यदि महती ध्येयसिद्धिः न खलु उत्तरकाले अपितु अधुनैव प्राप्तुम् इष्यते तर्हि तस्याः प्रज्वलतेजसः आवेगशक्तेः क्षिप्रगतेः च प्रसादः अनिवार्यः एव। एतादृशफलम् आवश्यकं चेत् तत् कार्यम् अनिवार्यम् एव। केवलं ज्ञानं बलं च
परात्परजनन्याः अनन्ये व्यक्तरूपे न स्तः तस्याः प्रकृतेः अन्यत् सूक्ष्मतररहस्यम् अपि अस्ति तद्विना ज्ञानं बलं च अपूर्णवस्तुमात्रं स्यात् पूर्णत्वं च सर्वाङ्गपूर्णं न भवेत्। तयोः ज्ञानबलयोः उपरि वर्तते शाश्वत सुषमायाः महाश्चर्यं दिव्य समाञ्जस्यानाम् अवगम्य रहस्यम् अप्रतिहत सार्वभौम श्री आकर्षणानां दुर्निर्वारं मोहकम् इंद्रजालं यत् वस्तूनि भूतानि शक्तिः च समाकृष्य एकत्र संहतानि करोति। सम्मिलनाय एकत्व साधनाय च विवशीकरोति येन निगूढ आनन्दः अवगुण्ठनस्य पृष्ठतः लीलां कर्तुं तानि आत्मनः लयतालान् रूपविशेषान् च कर्तुं पारयेत्। इयम् एव तत्र तस्याः शक्तिः।